ष्टागुम् अग्रे प्रममात्रदेवः प्रजापतिः प्रजया संविदानः प्रमुञ्जमानाः भुवनस्य रेको गातुम् धत्त यजमानाय देवाः भुभाकृतगुंशमानम् यतस्थाजीवन् देवानामप्येकृपाथः नाना प्राणो यजमानस्य पशुना यज्ञो देवेभिः सह देवयानः ेवम् देवानामप्यदुपाधः सत्याः सन्तु यजमानस्य कामाः यत्पशुर्मायमकृतो वापद्भिराहते अग्निर्मातस्नादेन स विश्वान्मुञ्चत्वगं हसः शमितार उपेतनयज्ञम् देवेऽभिरन्ध्रितम् पाशा पशुम् ब्रमुञ्चतबन्धाद्यज्ञपतिम् परि अतिथिःपाशम् प्रममात्रे तन्नमः पशुभ्यः पशुपदये करोमि रातीयम् तमधरम् कृणामि यन्द्विष्पस्तस्मिन्प्रतिमुञ्चामिपाशम् त्वामुदेतधिरेहव्यवाहकुम् श्रुतम् कर्तारमुत यज्ञियम् च अग्ने सदक्षः स भूत्वा सह जातवेदोऽवपयागच्छ देवान्त्वगुम् हि होता प्रथमो बभूधा घृते नत्वम् तनवो वर्धयस्त स्वाहा कृतगुम् हविरन्त्वदेवा स्वाहा देवेभ्यो देवेभ्यः स्वाहा कृसो अज्ञेतभोतिभिः सुबेराभिस्तरति वाजकर्मभिः यस्य त्वगुं सक्षमाविधा प्रहोत्रे पूर्व्यम् वचोज्ञये भरता बृहत् विपाञ्ज्योतीगुम् शिबिभ्रते न मेधसे अग्नेत्रिदेवादिनात्रिषधस्थातिस्रस्ते जिह्वानतजातपूर्वीः <laughs> स्रमुते प्रणवो देववातास्ताभिर्न प्राहि गिरोऽप्रयुच्छन् समाम् कर्मणा समिषा शिनोमीन्द्राविष्णो <laughs> अपसस्फारे अस्या द्विषेधा यज्ञन्द्रविणम् च धत्तमदिष्टैर्नः पतिषिः पारयन्त उभाजिज्ञसुर्णपराजयेथेन पराजिज्ञेकतरश्च नैना इन्द्रश्च विष्णो यदपः स्पृशेथाम् त्रेधा सहस्रम् विततैरयेथाम् त्रेण्यायोगम् शितवजातवेदस्तिस्र आजानी रुषतस्ते अग्ने ताभिर्देवानामवो यक्ष विद्वानथा भवयजमाना यशय्यो अग्न्यस्त्रेण त्रिधातोऽण्या क्षयति कविः तत्रे गुणरेकादशा गुञ्यः यक्षच्च विप्रयश्च नो विप्रो परिष्कृतः नभन्तामन्यके समे इन्द्राविष्णो द्रूहिताः शम्भरस्य न वपुरो न भतिम् शतम् परिचिनः सहस्रम् च साकगुम्हो अप्रत्यसुरस्य वीरान् पुरमाता महिषमन्वहेन दमेत्रा जहति निश्यन् सखे विष्णावितरम् विक्रमस्वा ओम् श्रीगुरुभ्रो नमः हरे ओम् अग्निनाभत्कोशमेव दिवे दिवे इदसंवेदवत्तमम् गोमागुम् अग्नेविमागुम् अश्वे यज्ञानुवत्सघासधमिरप्रमुष्यः इडावागुम् एषोऽशिरप्रजा देघोरे प्रतिबुद्धः स्वभावानो आर्जाय स्वसन्दे यः त्वष्टारमग्रियम् विश्वरूपमम्